नमो नमः। भवतां सर्वेषां सप्तमी कक्षाया बालकानां स्वागतम्। मया प्रस्तूयते सप्तमी कक्षाया संस्कृतामृतं पुस्तकस्य तृतीयो भागः। मातृभ्यः शतशो नमः इति पाठ्यांशं वयं पठन्तः सन्ति भवतां समक्षे आगच्छति भागः। अधुना देयकं निर्माय दास्यामि, मातुः सकाशाच्च धनं स्वीकरिष्यामि। ततः परं तस्य द्वावेव शब्दौ गुञ्जत स्म, देयकं धनं, देयकं धनम् इति। गृहं गत्वा गणेशः देयकस्यैकस्य निर्माणम् अकरोत्। तद्यथा कार्यम् आपणात् वस्तुं मानय, भ्रातृपाठनं, वृक्षसेचनं, योगः इति। एतद् देयकं स मातुः शय्याम् अस्थापयत्। अपरस्मिन् दिने यदा गणेशः निद्रानिवृत्तः सञ्जातः तदा स्वशय्यायां पत्रमेकम् अपश्यत्। तदप्येकं देयकम् आसीत्। तद्यथा कार्यं गर्भकाले 9 मासपर्यन्तम् उदरस्थापनं, मलमूत्रस्वच्छीकरणशुल्कं, वस्त्रभोजनादिव्यवस्थाशुल्कं, रुग्णावस्थायां रात्रिजागरणशुल्कं, संरक्षणशुल्कं। शुल्कं किमपि न। पाठः समाप्तः, पाठ्यांशः समाप्तः। इदानीं शब्दचर्चां कुर्मः। गुञ्जतः, भवन्तः जानन्ति यथा पुष्पेषु भ्रमरा गुञ्जन्ति, तद्वत् एव भ्रमरवत् गणेशस्य मनसि द्वावेव शब्दौ गुञ्जतः। अग्रिमः शब्दः अस्ति एतद् देयकम्। एतद् देयकं विग्रहं कुर्मः। एतद् देयकं। निद्रानिवृत्तः अर्थात् जाग्रतः, जाग्रतः। पत्रमेकम् अपश्यत्, विग्रहं कुर्मः। पत्रम् एकम् अपश्यत्। शब्दचर्चा समाप्ताः। इदानीं पश्यामः संस्कृतभावार्थम्। यदा गणेशः गृहम् आगच्छति तदा मार्गे चिन्तनं करोति, ओहो अधुना देयकं निर्माय दास्यामि, मातुः सकाशाच्च धनं स्वीकरोमि इति चिन्तनं तस्य मनसि आगच्छति। शब्दौ गुञ्जतः, देयकं धनम् इति। गृहं गत्वा साक्षात् गृहम् आगच्छति। गृहम् आगत्य स एकस्य देयकस्य निर्माणं करोति। देयकं मातुशय्यायाम् स्थापयति। मातापि किं करोति, अग्रिमे दिवसे मातापि तस्य शय्यायाम् एकं देयकं स्थापयति। तस्मिन् देयके गर्भकाले 9 मासपर्यन्तम् उदरस्थापनशुल्कं किमपि न आसीत्। एवमेव अनेकानि कार्याणि मात्रा करोति, तदा शुल्कं किमपि न स्वीकरोति। मात्राद्वारा यानि कार्याणि क्रियते तेषां कार्याणां शुल्कं किमपि न आगच्छति।
किमपि न आगच्छति। भवतां समक्षे हिंदी भावार्थः आगच्छति। वयं पश्यामः हिंदी भावार्थम। इस समय बिल निर्माण करके दूंगा और माता से धन स्वीकार लूँगा। इस प्रकार उसके मन में दो ही शब्द गूंज रहे थे, बिल धन, बिल और धन। घर जाकर गणेश ने एक बिल का निर्माण किया। उस एक बिल को उसने माता की सैया पर रख दिया। अगले दिन जब गणेश निद्रा से निवृत्त हुआ तो उसकी सैया पर भी एक पत्र देखा, वह भी एक बिल ही था। इस प्रकार आप हिंदी अर्थ को जान चुके हो, ऐसा मैं मान रहा हूँ। इदानीं भवतां समक्षे अभ्यासप्रश्नाः आगच्छन्ति। पश्यन्तु। गणेशः कस्य निर्माणम् अकरोत्? भवन्तः जानन्ति। मातुशय्यायां किं स्थापयत्? भवन्तः ज्ञातवन्तः, जानन्ति च। देयकम् इति शब्दस्य को अर्थः? भवन्तः अभ्यासकार्यं कुर्वन्तु इति। धन्यवादः भवतां सर्वेषां सप्तमी कक्षाया बालकानां। धन्यवादः। नमो नमः। पुनर्मिलामः अग्रिमायां कक्षायां।